च भूषणम् चन्द्रं च द्विभुजं ज्ञेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं देवं सर्वाभरणभूषितम्। एतत्स्तोत्रं पठित्वा तु सर्वसम्पत्करं शुभम् क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्। इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवात् प्रमुच्येत नात्र कार्या विचारणा। इति श्रीब्रह्माण्डपुराणे उमामहेश्वरसंवादे दक्षिणखण्डे चन्द्रस्तोत्रं सम्पूर्णम्।